व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यमिति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य चतुर्थपादस्य व्याख्यानं चलति। अद्य कृभ्वस्तुयोगे सम्पद्यकर्तरिच्युः अव्यक्तानुकरणाद्व्यजपराधात् दनितौ डाच् मद्रात् परिवापणे समासान्ताः न पूजनात् किमक्षेपे इत्येतेषां सूत्राणां व्याख्यानं भवति। पूर्वं काशिका दृष्ट्या विचारः प्रवर्तते। कृभ्वस्तुयोगे कृभ्वस्तुयोगे सम्पद्यकर्तरिच्युः इति सूत्रस्य विषये व्याख्यानं कुर्वन् अत्र काशिकाकारः सूत्रस्वरूपे किञ्चित् परिवर्तनं विदधाति। अत्र अयं काशिकाकारः सूत्रस्य स्वरूपम् अभूत तद्भावे कृभ्वस्तुयोगे सम्पद्यकर्तरिच्युः इति स्वरूपं स्वीकरोति। तत्र स्वीकारे मुख्यं कारणं वर्तते, यतो हि भाष्यकारः सूत्रस्वरूप विषये एकं वार्तिककार दृष्ट्या अत्र स्वीकृतवान्। च्युबुधौ अभूत तद्भाव ग्रहणम्। एतत् वार्तिकम् अंगीकृत्य अयं काशिकाकारः सूत्रे अभूत तद्भावे कृभ्वस्तुयोगे सम्पद्यकर्तरिच्युः इति संपूर्णं सूत्रस्वरूपं स्वीकृतवान्। पाणिनीय अष्टाध्याय्यां कृभ्वस्तुयोगे सम्पद्यकर्तरिच्युः इत्येव पाठः कृतः वर्तते। अस्तु, तावत् एतस्य व्याख्यानं कुर्वन् कथयति काशिकाकारः, कारणस्य विकाररूपेण अभूतस्य तदात्मना भावः अभूत तद्भावः। कारणस्य विकाररूपेण अभूतस्य अविद्यमानस्य तदात्मना तद्विद्यमानत्वेन भावः तादृशं स्वीकारः तद्धर्मारोपत्वात् इति अभूत तद्भावः कथ्यते। तत्र सम्पद्यते कर्ता, अत्र सम्पद्यतेः कर्ता तत्र सम्पद्यकर्ता वर्तमानः सम्पद्यकर्तरि प्रातिपदिकात् अभूत तद्भावे गम्यमाने कृभ्वस्तिभिः धातुभिः योगे च्यु प्रत्ययः भवति इति सूत्रार्थः सम्पद्यते। तत्र संपूर्वक पदधातुः अत्र उपपदत्वेन वर्तते। तस्य धातुः यः कर्ता स एव सम्पद्यकर्ता भवति। सम्पद्य तत्र वर्तमानात् सम्पद्यकर्तरि प्रातिपदिकात् अभूत तद्भावे गम्यमाने क्री भू अस् एते धातवः वर्तन्ते। क्री धातुः, भू धातुः, अस् धातुः।
उपदत्वेन एते धातवः वर्तन्ते। तो एतैः धातुभिः योगे अत्र ची प्रत्ययः भवति। यथा अशुक्लः शुक्लः संपद्यते अथवा अशुक्लः अशुक्लं शुक्लं करोति इति विग्रहे शुक्ली करोति इति प्रयोगः जायते। अत्र संपद्य धातुः कर्ता अत्र भवति शुक्ल शब्द शुक्ल प्राति इति शुक्ल इति प्रातिपदिकम्। तस्मात् शुक्ल प्रातिपदिकात् क्री धातौ परे क्री भू अस धातौ परे अत्र एते प्रयोगः वर्तन्ते। क्री भू अस एते धातवः अत्र क्री धातुः योगः वर्तते। समाध्येतुः अत्र क्री धातुः योगे अत्र संपद्य कर्ता यः वर्तते अत्र शुक्लः अथवा अस्मात् शुक्ल प्रातिपदिकात् अत्र च्वि प्रत्ययः भवति। तेन च्वि प्रत्यय कृते च्वि इत्यत्रापि केवलम् इ इत्यवशिष्यते। तस्य दीर्घे सति अत्र इत्यादि कार्ये कृते सति अत्र शुक्ली भवति शुक्ली करोति एवं प्रयोगाः वर्तन्ते। अतः शुक्ली करोति इति प्रयोगः जायते। एवं मलिनं शुक्ली करोति एवं मलिनं शुक्ली करोति इति प्रयोगः भवति। एवं शुक्ली भवति। अशुक्लः शुक्लः संपद्यते सः भवति इति शुक्ली भवति। एवं अशुक्लः शुक्लः संपद्यते सः भवेत् इति शुक्ली स्यात्। एवं घटी करोति मृदं घटी भवति घटी स्यात् एवं भूताः एते प्रयोगाः वर्तन्ते। अभूत तद्भाव इति किम् अर्थात यत्र अभूत तद्भावः नास्ति तत्र न भवेत् इति कृत्वा अत्र अभूत तद्भावः इति कृतं वर्तते। शुक्लं करोति इत्येव केवलं अत्र शुक्ली करोति इति न भवति। नात्र प्रकृतिः विवक्षिता। कृभ्वस्ति किं कृभ्यस्ति योगे इति किम् अशुक्लः शुक्लो जायते अत्र तत्र जनि प्रादुर्भावे धातुः वर्तते न तु कृभु अत्रापि स्यात्। संपद्य कर्तरि इति किम् यावता अभूत तद्भाव सामर्थ्यात् लब्धमेव संपद्य कर्तृत्वम्। अतः संपद्य कर्तरि कथनस्य का आवश्यकता वर्तते। अभूत तद्भाव इत्यस्य सामर्थ्यात् एव तत्र लब्धः स्यात्। उच्यते कारकान्तर संपत्तौ मा भूत्। यत्र कारकान्तर संपत्ति भवति तत्र न भवेत्। यथा अदेव गृहे देवगृहे संपद्यते अत्र संपद्य कर्ता नास्ति अपितु संपद्य इत्यस्य अधिकरणं वर्तते। तो अधिकरणेपि न भवेत् इति कृत्वा अत्र संपद्य कर्तरि इति कथितं वर्तते। देवगृहस्य आधेय विशेष संबन्धेन अभूत तद्भावः सत्त्वाधिकरणस्य न कर्तुः अस्मात् हेतोः अत्र न वर्तते। एवं काशिकाकारः एतस्य सम्यक् व्याख्यानं कृतवान्। अद्य एतस्य विषये या चर्चा जाता तत्र अग्रे वयं पश्यामः कीदृशः विचारः आयाति तत्र भाष्यग्रन्थे एतस्य सूत्रस्य विषये पश्यामस्तावत्। यथा पूर्वमेव अस्माभिः कथितमासीत् यत् एतत् सूत्रविषये अभूत तद्भावग्रहणस्य आवश्यकता वर्तते। यथा वार्तिककारः अत्र सूचितवान् आसीत् तद्रीत्या एव काशिकाकारः अभूत तद्भावे इति पदम् अत्र योजितवान् सूत्रे एव। तद्वार्तिकम् इत्थमस्ति च्युविधौ अभूत तद्भाव ग्रहणं करणीयम्। अर्थात् च्युविधौ अभूत तद्भाव ग्रहणं कर्तव्यम्। कथं कर्तव्यम् इहमाभूत संपद्यन्ते यवाः संपद्यन्ते शालयः। तत्संपद्यन्ते यवाः संपद्यन्ते शालयः अत्र न भवेत् इति कृत्वा अत्र ग्रहणं क्रियते। यतोहि अत्र कर्मणि अत्र लकारः वर्तते संपद्यन्ते यवाः संपद्यन्ते शालयः इत्यत्र समाध्येतोः अत्र कर्तरि इति ग्रहणं कृतं वर्तते। अत्र यतोहि अत्र अभूत तद्भावोऽपि नास्ति। यत् सामान्यरूपेण संपद्यन्ते यवाः संपद्यन्ते शालयः इति अत्र कथनं वर्तते। अभूत यद्यपि यवाः अत्र कर्तरि एव तत्र विधाने एते भवितुमर्हन्ति। संपद्यन्ते स्वयमेव संपद्यन्ते
पक्वाः भवन्ति इत्यर्थः इति तस्य तात्पर्यं वर्तते। तो पक्वा भवन्ति यवाः तात्पर्ये सम्पद्यन्ते यवा सम्पद्यन्ते शालयः इत्युच्यते तदा कर्तरि एव प्रत्ययः। किन्तु देवदत्तेन यवाः सम्पद्यन्ते एव रूपेण यदा उच्यते तदा तादृशं स्वरूपं भवितुमर्हेत्। अस्तु तावत्। अत्र अभूत तद्भावः नास्ति। यदा असम्पद्यमानाः यवा सम्पद्यन्ते इति चेत् स्यात् तर्हि अभूत तद्भावः स्यात्। अत्र अभूत तद्भावाभावात् अत्र यव शब्दात् अत्र च्युः प्रत्ययः न भवति इति कृत्वा अत्र च्युविधौ अभूत तद्भाव ग्रहणं कर्तव्यम् इति वार्तिककारः स्वीकृतवान्। अभूत तद्भाव ग्रहणं वार्तिके दृष्ट्वा अन्यैः सूत्रे प्रक्षिप्तम्। अभूत तद्भाव ग्रहणं वार्तिके दृष्ट्वा अन्यैः अर्थात् काशिकाकारादिभिः सूत्रे प्रक्षिप्त अर्थात् सूत्रे तत्पदं योजितवन्तः इति तात्पर्यं वर्तते। अथ क्रियमाणेऽपि वै अभूत तद्भाव ग्रहणे इह कस्मात् न भवति सम्पद्यन्तेऽस्मिन् क्षेत्रे शालयः। अत्र कथं न सम्पद्यते? एतस्य विषये प्रश्नस्य विषये कैयटः किञ्चित् वक्ति। कैयटः कथयति अभूत्वा भवन्ति सम्पद्य कर्तारश्च इति च्युः प्रसङ्गः। अभूत्वा भवन्ति अर्थात् ते वस्तुतः न सन्ति तथापि ते तत्र सत्तात्वेन अङ्गीक्रियन्ते तदैव सम्पद्य कर्तारः यः वर्तते तस्मात् कर्तृवाचकात् पदात् च्युः प्रत्ययः भवति एव तस्य तात्पर्यम्। एतच्च उपलक्षणं कृभ्वस्ति ग्रहणम्। कृभ्वस्ति अत्र एतच्च उपलक्षणं कृभ्वस्ति योगाभावात् अत्र च्वेर प्रसङ्गात्। तो कृभ्वस्ति ग्रहणं यत् वर्तते तो कृभ्वस्ति अत्र च्वेः अत्र एतच्च केवलं कथनं वर्तते च्युः प्रसङ्गः उपलक्षणतया। वस्तुतः कृभ्यस्ति यत्र योगः वर्तते तत्र च्युः इत्यस्य प्रसङ्गः भवति न भवति। तस्मात् इदम् उदाहरणं भवन्ति अस्मिन् क्षेत्रे शालयः। तस्मात् इदम् उदाहरणं भवन्ति अस्मिन् क्षेत्रे शालयः तद्विषयकः एवं अत्र एतद् उदाहरणं वर्तते। अत्र नागेशापि किञ्चित् वक्ति सम्पद्यन्ते यवाः अपि इत्यप्येवं भवन्ति यवाः इत्युदाहरणं बोध्यम्। सम्पद्यकर्तरि इत्यत्रस्मादेव निपातनात् कर्तरि पाघ्रादित्वाभावेऽपि शः अत्र वर्तते। दिवादित्वात् अत्र शन् प्रत्ययः सम्पद्यमाने भ्वाद्यर्थकर्तरीत्यर्थः। अत्र कर्म सम्पद्यमाने इत्यत्र यः उच्यते तो सम्पद्यमाने इति भ्वाद्यर्थकर्तरि अत्र प्रत्ययः वर्तते। अत्र कर्मधारयः समासः वर्तते। सम्पद्य सम्पद्यश्चासौ कर्तः इति सम्पद्यकर्ता एवं रूपेण अत्र प्रकृति अत्र उत्तरं ददाति एतद्विषये। क्षमताम्। अत्र पूर्व यत् कथनं वर्तते च्युविधा बभूत तद्भाव ग्रहणम् इत्यस्य पूर्वकं तत्र एतद्वार्तिकं वर्तते प्रकृति विवक्षा ग्रहणं च अर्थात् प्रकृति विवक्षा ग्रहणं करणीयम्। प्रकृति विवक्षा ग्रहणं करणीयम्। एतस्य किं तात्पर्यं वर्तते एतस्य विषये अत्र कैयटः सम्यक् विचारयति। सः कथयति तेन अत्र प्रकृतेः अविवक्षत्वात् च्वेर अभावः। अत्र प्रकृति विवक्षा ग्रहणं करणीयं। प्रकृति विवक्षा यत्र नास्ति तत्र न भवति। अतएव तेन अत्र एतस्य विषये प्रकृतेः अविवक्षितत्वात् प्रकृतिः अविवक्षिता वर्तते इति कृत्वा अत्र न भवति च्युः प्रत्ययः। यदा प्रकृतेरेव विकारात्मता तत्र विकारात्मताम् आपद्यमाना विकार भेदेन भवनक्रियायां कर्तृ विवक्षते। यदा प्रकृतिरेव विकारताम् आपद्यमाना यदा प्रकृतिरेव विकारताम् आपद्यमाना विकार भेदेन भवनक्रियायां कर्तृत्वेन विवक्षते तदा च्युः प्रत्ययः भवति। यदा अंकुरी भवन्ति यवाः इत्यत्र अत्र अभूत तद्भाव एव प्रकृति विवक्षा ग्रहणेन व्याख्यातः इत्याहुः। येन रूपेण प्राग अभूतं कारणं तेन रूपेण तस्य भावः एव अभूत तद्भावः इत्युच्यते इति पूर्वं व्याख्यातमासीत्।
तस्य आश्रयणादेव अत्र अतिप्रसंगस्य अभावः भवति। संपद्य कर्तृत्वादेव अभूत तद्भावे लब्धे पुनः तदुपादानात् यथोक्त विशेष लाभः अथवा जन्म ग्रहणे कर्तव्ये अभूत तद्भाव ग्रहणात् यथोक्तार्थ परिग्रहणं भवति। विकार शब्दाच्च प्रकृति विकार भेद विवक्षायां प्रकृतौ विकारावस्थायां प्राप्नुवत्यां वर्तमानात् स्वार्थेपि चित् प्रत्ययः भवति। एवं रूपेण चित् प्रत्यय विषये व्याख्यानमत्र जातं वर्तते। अथवेत्यादि कैयटकथनमादाय अत्र किञ्चित् विचारयति नागेशः। सः कथयति अथवा जन्मेति प्रकृति विकार भेद विवक्षायाम इत्यस्य तद घटित सादृश्य विवक्षाम इत्यर्थः। अभेद इति पाठे सादृश्य मूलक अभेद विवक्षायाम इत्यर्थः तस्य कृतः वर्तते। विकारावस्थायां प्राप्नुवत्यां प्रकृतौ वर्तमानात् अत्र संपद्य कर्तृवाचकात् शब्दात् अत्र च्युः प्रत्ययः भवति कृभ्यस्तु योगे। एवं रूपेण एतस्य अर्थः सम्पद्यते। अग्रे तावत् वार्तिकमस्ति समीपादिभ्यः उपसंख्यानं कर्तव्यम्। तथा समीप शब्दादपि अत्र च्युः प्रत्ययः भवति, समीपी भवति। असमीपः समीपः सम्पद्यते, समीपः जायते इति समीपी भवति। एवं अभ्यासी भवति। अनभ्यासः अभ्यासः सम्पद्यते, अभ्यासः भवति इति अभ्यासी भवति। एवं अन्तिकी भवति इत्यत्र। अनन्तिकः अन्तिकः न अन्तिकः अन्तिकः सम्पद्यते इति अन्तिकी भवति। तो एवं रूपेण अत्र वर्तते। अत्र प्रकृति विकार भावात् न प्राप्नोति इति वचनात्। अतः अत्र समीपादिभ्यः उपसंख्यानमिति पृथक्तया वार्तिकं कृतं वर्तते। किं पुनः कारणं न सिद्ध्यति? नहि असमीपं समीपं भवति। किं तर्हि असमीपस्थं समीपस्थं भवति। तत्तर्हि वक्तव्यम् उच्यते न वक्तव्यम्। तत्र तास्थ्यात् ताच्छाप्यं भवति। अत्र असमीपस्थस्य तस्य समीपस्थानित्व भावात् अत्र सूत्रेण प्रत्ययः सिद्ध्यति इत्यर्थः। अर्थात् असमीपस्थितमपि समीपस्थितं मत्वा तथा प्रयोगः क्रियते तस्य तात्पर्यम् आयाति। तो इत्थम् एतत् सूत्रस्य व्याख्यानं भगवता भाष्यकारेण विहितं। तस्य भाष्य व्याख्यानं च कैयटनागेशाभ्यां तत्र विहितं, यच्च अतीव शोभनं तर्कसङ्गतं च। अग्रे तावत् सूत्रं वर्तते अव्यक्तानुकरणात् व्यजवरार्धात् दनितौ डाच् इति। एतत् सूत्रस्य व्याख्यानं कुर्वन् अत्र काशिकाकारः वदति यत् यत्र ध्वनौ अकारादयः वर्णाः विशेष रूपेण न व्यज्यन्ते सः अव्यक्तः इत्युच्यते। अव्यक्त पदार्थः का इति विषये पूर्वं विचारयति। यत्र ध्वनौ अकारादयः वर्णाः विशेष रूपेण न व्यज्यन्ते अर्थात् व्यक्ताः न भवन्ति तदा ते अव्यक्ताः इत्युच्यन्ते। सः अव्यक्तः। तस्य अनुकरणं यद् वर्तते तत् अव्यक्तानुकरणम्। तत् यद् अव्यक्तानुकरणं तत् द्व्यच अवरार्थम यस्य अर्थात् तत्र द्व्यच अवरार्थम वर्तते। यस्य तत् द्व्यजवरार्थम भवति। अवर शब्दात्र अपकर्षे वर्तते अर्थात् द्व्यच यस्य अपकृष्टः वर्तते। तो यस्य अपकर्षे क्रियमाणे सुष्ठु न्यूनम अर्धम द्व्यचकम संपद्यते। यस्यापकर्षे क्रियमाणे
सुष्ठु न्यूनम अर्थम द्व्यचकम संपदते तस्मात् व्यक्तानुकरणात् अनितिपरात् प्रातिपदिकात् डच प्रत्ययः भवति कृभ्यस्तु योगे इत्यस्य तात्पर्यं वर्तते। तस्य किं भवति अग्रे तस्य च द्विर्वचने कृते द्व्यजवरार्थं ततः प्रत्ययः। अत्र एकं वार्तिकम् अत्र आयाति डाचि बहुलं द्वे भवतः इति विषय सप्तमी। अत्र डाच इत्यत्र विषय सप्तमी अर्थात डाच प्रत्यय विषय है। डाच विवक्षे द्विर्वचनमेव पूर्वं क्रियते पश्चात प्रत्ययः भवति यथा पटपटा करोति। अत्र तो पटत पटत करोति इति विग्रह भवति अत्र विवक्षायां। तदा अत्र डाच प्रत्ययः भवति तेन पट पटा पट पटा अत्र करोति इति भवति। पटत पटा भवति पटत पटा स्यात् दम दमा करोति दम दमा भवति दम दमा स्यात् इत्यपि अत्र वर्तते। एवं रूपेण एतस्य व्याख्यानम् अत्र कृतं वर्तते। अग्रे तावत् अत्र पदकृत्य चिन्तनमपि अस्ति। अत्र अव्यक्तानुकरणात् इति किम् इति प्रश्नः। तस्य उत्तरे काशिकाकारः समाधाति यत् दृशत् करोति। अत्र दृशत् इति शब्दः अनुकरण विषयेन प्रयुक्तः वर्तते यतः व्यक्तानुकरणाभावात् अत्र न भवति। एवं द्व्यजवरार्थात् इति किम् यथा श्रत् करोति अत्याध्वचात् अपि न्यूनः भवति अस्मात् हेतुना भवति। अवरग्रहणं करोति यत् खरट खरटा करोति अत्र द्वजात् इत्यस्य अवरत्वं नास्ति अत्र त्यच वर्तते अतः अत्र न भवति। एवं त्रपट त्रपटा करोति अनिताविति किं पठित पठिति करोति अत्र इति इति परवर्तते तथा न भवति अत्र। एवं एवं अग्रे तावत् चकारः अत्र वर्तते। डाच प्रत्ययः चकारः स किमर्थः स्वराद्यर्थः अर्थात् स्वरित बाधनार्थः वर्तते। अत्र चितः इति अन्तोदात्तं भवति अन्तोदात्त विधानः वर्तते। अना पठत् इति तकारस्य इत्संज्ञकात् तत्र स्वरितः स्यात् टित्स्वरितम् इत्यनेन। तो पट पटापि अत्र स्वरितो वा निदात्तो पदात् इति स्वरितो न भवति। केचित् द्व्यजवरार्थात् इति यकारं पठन्ति स स्वार्थिकः इति विज्ञेयः इति एव रूपेण एतस्य विचारः अत्र काशिका ग्रन्थे वर्तते। पश्यामस्तावत् वयं भाष्यग्रन्थम् एतद् विषये। भाष्यकारः अत्र कथयति पूर्वम् अत्र प्रश्नः एव तस्य भवति किमर्थम् अत्र चकारः वर्तते डाच् इत्यत्र चकारः अनुबन्धः किमर्थः उच्यते स्वरार्थः। चितः अन्तोदात्तः भवति इति अन्तोदात्तं यथा स्यात् एतदर्थं डाच् इत्यत्र चकारः अनुबन्धः कृतः वर्तते। भाष्यकारः कथयति एतत् प्रयोजनं तु एतस्य नास्ति नैतदस्ति प्रयोजनम् एकाचयं तत्र नार्थः स्वरार्थेन चकारेण अनुबन्धेन। यतोहि अत्र चितः इति अन्तोदात्तार्थं भवान् वदति डाच् प्रत्ययः एकाच वर्तते तो प्रत्ययः द्विदात्तः इति रीत्या स्वयमेव तस्य उदात्तता स्यात् पुनः अत्र चकारग्रहणं किमर्थम् इति प्रश्नः तथैव राजते एव। एकाचयं तत्र नार्थः स्वरार्थेन चकारेण अनुबन्धेन प्रत्ययस्वरेणैव सिद्धम् तदा उत्तरं भवति डाच् चित्करणं विशेषणार्थम्। डाच् इत्यत्र यत् चित्करणं वर्तते तत् विशेषणार्थं वर्तते अर्थात् सूत्रेषु यत्र डाच् ग्रहणं स्यात् तेन डाचः ग्रहणं स्यात् एतदर्थम् अत्र डाच् इत्यत्र चकारस्य ग्रहणं कृतं वर्तते। अतः उत्तरं पठति जाति चित्करणं विशेषणार्थं वर्तते डाच् चित्करणं क्रियते विशेषणार्थं न तु स्वरार्थं। क्व विशेषणेन अर्थः क्व विशेषणेन इत्यस्य प्रयोजनं वर्तते
उच्यते तत्सूत्रमस्ति लोहितादिडाजभ्यः क्यश। अत्र डा इत्युच्य माने अत्र इडा अतोपि प्रसज्येत, अतः अत्र डाचित्यत्र कथं वर्तते। इदं तर्हि प्राप्नोति नाभा पृथिव्या निहतो दविद्युत् दविद्युतत् अत्र तस्मात् चकारः अत्र कर्तव्यः, तस्य आवश्यकता वर्तते। एवं रूपेण एतस्य विषये समाधानं जातम्। अग्रे तावत् सूत्रमस्ति मद्रात् परिवापणे। मद्रात् परिवापणे इति सूत्रविषये किमपि व्याख्यानं भाष्यकारस्य नास्ति। अग्रे तावत् सूत्रं समासान्ताः इति अधिकारसूत्रं वर्तते। अनयोः सूत्रयोः विषये अत्र स्वीयं विचारं प्रस्तौति काशिकाकारः। काशिकाकारः अत्र विचारेण कथयति मद्रात् परिवापणे इति यत् सूत्रं वर्तते, एतच्च सूत्रम् अत्र मद्रात् परिवापणे विद्यमानात् अत्र डाच इति प्रत्ययं विदधाति क्रियधातोः योगे। अत्र परिवापण इति पदार्थः कः इति शंका भवति। अत्र परिवापणं नाम मुण्डनं। मुण्डनं यद् भवति तत् परिवापणं कथ्यते। मद्र शब्दः अत्र मंगलार्थः। मंगलं मुण्डनं करोति इति मद्रा करोति। मद्रं करोति अर्थात् मंगलं मुण्डनं करोति। एवं मद्र शब्दात् अत्र डाच प्रत्यय कृते सति मद्रा करोति इति रूपं भवति। एवं भद्राच्चेति वक्तम् इत्युक्तं वर्तते, अर्थात् भद्र शब्दादपि भवति। तेन भद्रा करोति न पितः कुमारम् इति प्रयोगः जायते। परिवापणे इति किं भद्रं करोति इत्येवं रूपेण एतस्य विचारः जायते। इत्थम् अत्र एतत् सूत्रं व्याख्यातं भवति काशिका ग्रन्थे। अग्रे तावत् यत् सूत्रं समासान्ताः वर्तते, अधिकारसूत्रं, तस्य विषयेपि शोभनविचारः काशिका ग्रन्थे कृतः वर्तते। काशिकाकारः कथयति एतत् सूत्रम् अधिकारसूत्रमस्ति। एतस्य अधिकारः पादपरिसमाप्तेः वर्तते। आपादपरिसमाप्तेः ये प्रत्ययाः विहिताः ते समासस्य अन्तावयवाः एकदेशाः भवन्ति। तद्ग्रहणेन सर्वस्यापि ग्रहणं भवति इति ज्ञातव्यं वर्तते। प्रयोजनं किमस्ति? प्रयोजनम् इदम् अस्ति, यदा अव्ययीभावसमासस्य भवति, द्विगुसमासः भवति, द्वन्द्वसमासः भवति, तत्पुरुषसमासः भवति, बहुव्रीहिसमासः भवति, तदा तस्य समासान्त विशिष्टस्य शब्दस्य एता संज्ञा भवन्तु एतदर्थमत्र वर्तते। यथा अधिराजम् इति वर्तते। अत्र राज्ञि इति अधिराजम्, राज्ञः समीपे इति उपराजम्। अत्र राजन् शब्दात् अत्र टच समासान्त प्रत्ययः भवति अनश्य इति सूत्रेण। तेन टिलोपे सति अधिराज उपराज इति शब्दः यत्र नाविवादतों पंचम्याः इत्यनेन सुइत्यस्थाने अमिसति अधिराजम् उपराजम् एते शब्दाः सिद्ध्यन्ति। तो एवं विधि अत्र भवति। एवं द्विपुरी त्रिपुरी अत्र द्वयोः पुर्योः द्वयोः पुरोः समाहारः तिसॄणां पुरीणां समाहारः ये पुराणां त्रयाणां पुरां समाहारः इति विग्रहः भवति द्विगुसमास विषये। तदा द्विगुसमासे कृते सति अत्र द्विगो हि सूत्रेण घी प्रत्यय कृते सति द्विपुरी त्रिपुरी इति रूपं जायते। एवं कटक
कटकवलयिनी शंखनूपुरिणी कोश निषदिनी स्रक्त्वचिनी एते प्रयोगाः अर्थ वर्तन्ते। अत्र किमस्ति? अत्र तत्पुरुष समासः वर्तते। कटस्य कवलयिनी, शंखस्य नूपुरिणी, कोशस्य निषदिनी, स्रक्त्वचिनी। तो एवं अत्र द्विगु समासः भवति। अत्र द्वन्द्वोपताप गर्ह्यात् एवं रूपेण एतस्य सिद्धि जाते। तो इत्थम् एतस्य विषये अत्र व्याख्यातं वर्तते। एवं विधुरः प्रधुरः, अत्र विधुरः प्रधुरः इत्येव विगतः धुरः इति विधुरः, प्रगतः धीरः इति प्रधुरः। तत्पुरुषः अपि भवति। तत्पुरुषे तुल्यार्थ इत्येष स्वरो अत्र जायते। जैसे उच्चैः धुरः नीचैः धुरः बहुव्रीहि प्रकृत्या पूर्वोदम इत्यत्र समासे सति कार्यम् अग्रे भवति जायते। तो एवं एतत् सूत्रस्य व्याख्यानम् अत्र कृतं वर्तते समासान्तस्य इति सूत्रस्य विषये। पश्यामस्तावत् वयं भाष्यग्रन्थं भाष्ये समासान्तः इति सूत्रे कीदृशः विचारः वर्तते। मद्रात् परिवापणे इति सूत्रे तु भाष्ये केवलम् एतदेव उच्यते भद्राच्चेति वक्तव्यम् इत्येव केवलं वार्तिकमस्ति। तेन भद्रा करोति इति अत्र सिद्ध्यति। अत्र समासान्ताः इत्यधिकार सूत्रे विषये अत्र भाष्यकारः कथयति अन्तग्रहणं किमर्थम्। समासान्ताः इत्यत्र समासाः इत्येव सूत्रं भवतु। अत्र समासान्ताः इति अन्तग्रहणं किमर्थम् उच्यते। अन्तः यथा स्यात्, अन्तः स्यात् उच्यते। तस्य प्रयोजनं तु नास्ति। यतो हि प्रत्ययपरत्वेनापि एतत् सिद्धम्। अत्र प्रत्ययः इति अधिकारसूत्रं परश्चेत् अधिकारसूत्रम्। तो प्रत्ययः इत्यधिकार सूत्रेण तस्य प्रत्ययसंज्ञा परस्य इति सः प्रत्ययः परे भवति। अनेन रूपेण स्वयमेव तस्य स्वरूपं सिद्ध्येत। समासान्तोऽपि प्रत्ययः कश्चन वर्तते, सोऽपि अन्तः स्यात्, अन्तावयवः स्यात्, अन्ते स्यात् इत्येव रूपेण वर्तते। अतः पुनः अन्तग्रहणस्य का आवश्यकता वर्तते इति प्रश्नः जायते। अत्र उच्यते अन्तः यथा स्यात्, तो प्रत्ययपरत्वेनापि तत्सिद्धम्। इदं तर्हि प्रयोजनं तद्ग्रहणेन ग्रहणं यथा स्यात्। तद्ग्रहणेन तद्ग्रहणं यथा स्यात्। प्रश्नः भवति कानि पुनः तद्ग्रहणस्य प्रयोजनानि। उच्यते समीपवचनम् अन्तशब्दं मत्वा। अत्र प्रश्नः भवति अन्तग्रहणं किमर्थम्। अवयवावचनाश्रयेण अत्र उत्तरं भवति अन्तः यथा स्यात्। अत्र इतरो भवति इत्युक्त्वा अत्र उच्यते अत्र तद्ग्रहणं किमर्थम्। इदं तर्हि प्रयोजनं तद्ग्रहणेन ग्रहणं यथा स्यात्। कानि पुरा तद्ग्रहणस्य ग्रहणप्रयोजनानि। तत्र समीपवचनम् अन्तःशब्दं मत्वा प्रश्नः अवयववचनाश्रयेण अत्र उत्तरमन्तः यथा स्यात्। इतरे अगृहीत अभिप्रायः नैतदस्ति प्रयोजनम्। इतरोऽपि अभिप्रायं प्रकाशनं तत् इदं तर्हि प्रयोजनं। तर्हि तद्ग्रहणेन ग्रहणीयं यथा तस्य ग्रहणेन ग्रहणं यथा स्यात्। तस्याः प्रकृतेः ग्रहणेन तस्य प्रत्ययान्तस्य अपि ग्रहणं स्यात् इति तात्पर्यं वर्तते। कानि पुनः तद्ग्रहणस्य प्रयोजनानि। तद्ग्रहणस्य प्रयोजनं किं वर्तते। उच्यते प्रयोजनम् अव्ययीभाव द्युगुद्वन्द्व तत्पुरुष सिद्धिः यावत् वर्तते। एवं अत्र प्रयोजनम् उक्तं। प्रयोजनम् अव्ययीभावा द्विगु द्वन्द्व तत्पुरुष बहुव्रीहि संज्ञा अर्थात् प्रत्यय विशिष्टस्य तत्र अव्ययीभाव इति संज्ञा स्यात्, द्विगु इति संज्ञा स्यात्, द्वन्द्व इति संज्ञा स्यात्, तत्पुरुष इति संज्ञा स्यात्, बहुव्रीहि इति संज्ञा स्यात्। एतदर्थं तत्र ग्रहणं वर्तते। अत्र
प्रयोगोपि दत्ताः वर्तन्ते। यथा प्रतिराजम उपराजम अव्ययीभावस्य अव्ययीभावश्च समासः भवति नपुंसकलिङ्गः भवति नपुंसकलिङ्गता यथा स्यात्। उच्यते एतत् प्रयोजनं तु नास्ति। लिङ्गम् अशेषं लोकाश्रयत्वात् लिङ्गस्य, तो लिङ्गस्य तत्र निश्चयः भवति लोकात् एव, तर्हि तेनैव स्यात्। कथं पुनः एतस्य प्रयोजनं भवता उच्यते? इदं तर्हि पूर्णाभिभावदतों तो पंचम्यः इति विधिर्यथा स्यात्। तत्र न विभव तत्र अकारान्तं मत्वा न विधत्तं तो पंचम्यः इति सूत्रेण तत्र विभक्तेः स्थाने अं भवति। पूर्वरूपे सति तस्य अधिराजम् उपराजम् एवं रूपेण तत्र प्रयोगाः जायन्ते। एवं द्विगुसंज्ञा च प्रयोजनं वर्तते। पंचगवम् इत्यत्र पंचानां गवां समाहारः, अत्र टचि सति पंचगवम् इति भवति। एवं दशगवम् इति भवति। द्विगुश्च समासः नपुंसकलिङ्गः भवति नपुंसकलिङ्गता यथा स्यात्, एतदपि जायते। उच्यते एतदपि प्रयोजनं नास्ति नपुंसकलिङ्गता विषये, लिङ्गम् अशेषं लोकाश्रयात् लिङ्गात्। इदं तर्हि प्रयोजनं द्विपुरी त्रिपुरी द्विगोः अत्र अकारान्तादिति ईकारः यथा स्यात्। उच्यते एतदपि प्रयोजनं नास्ति। पूर्वशब्दः अयम् अकारान्तः तेन समासः भविष्यति अतश्च आकारान्तः, तर्हि एवं रूपेण तस्य ईत्वे सति अत्र द्विपुरी त्रिपुरी इति जायते। तो क्षेमे सुभिक्षे कृत संचयानि पुराणि राज्ञां विनयन्ति कोपम् इत्युक्तं वर्तते। क्षेमे सुभिक्षे कृत संचयानि पुराणि राज्ञां विनयन्ति कोपम् इदं तर्हि प्रयोजनम् अत्र वर्तते। द्विधुरी त्रिधुरी दिगोरपि अकारान्तात् अत्र ङीप् जायते दिगोश्च सूत्रेण तदर्थम् अत्र वर्तते। एवं द्वन्द्व विषये द्वन्द्व संज्ञा च प्रयोजनं। यथा यत् त्वाक् वाक्त्वचम्, अत्र वाक्ष त्वक्ष इति वाक्त्वचम्। एवं स्रक्ष त्वक्ष इति स्रक्त्वचम्। अत्र एवं द्वन्द्वः समासः भवति नपुंसकलिङ्गः भवति नपुंसकलिङ्गता यथा स्यात्। एतद् अत्रापि उच्यते एतत् प्रयोजनं न भवितुमर्हति यत् लिङ्गस्य निश्चयः तु लोकादेव भवति। तर्हि अपरः कश्चित् प्रयोजनविशेषः स्यात्। किञ्च तत् उच्यते इदं तर्हि प्रयोजनं कोशश्च निशश्च कोशनिशम् कोशस्य निषदम् इति भवति। एवं प्रयोगः भवति। एवं कोशनिषदनी द्वन्द्वोपतापगर्ह्यात् प्राणिस्थादिनिः इति सूत्रेण अत्र इनिः प्रत्ययः भवति द्वन्द्वात्। अतएव अत्र कोशनिषदिनी इति प्रयोगः अत्र जायते। एवमेव तत्पुरुष समासः अपि प्रयोजनः भवति। तत्पुरुष समास विषये प्रयोजनं तत्पुरुष समास संज्ञा च प्रयोजनं वर्तते। यत्र परमधुरा अत्र परमधुरा उत्तमधुरा अत्र परमलिङ्गं तत्पुरुषः इति परमलिङ्गता यथा स्यात् अस्यापि खण्डनं करोति। एतदस्ति प्रयोजनम् उत्तरपदार्थ प्रधानः तत्पुरुषः। तर्हि इदं तर्हि प्रयोजनम् अर्थधुरा एतदपि नास्ति प्रयोजनं लिङ्गमशेषं लोकाश्रयात्वात् लिङ्गस्य उच्यते। तर्हि किं प्रयोजनम् उच्यते इदं तर्हि निर्धुरः अव्ययं तत्पुरुषे प्रकृतिस्वरं भवति इत्येव एष स्वरः यथा स्यात्। तत्र एवं एतस्य समाधानं कृतम्। अग्रे तत्र बहुव्रीहि विषये समाधानं प्रस्तौति। बहुव्रीहिसंज्ञा च प्रयोजनम्। अत्र उच्चधरः नीचधरः बहुव्रीहि तत्र बहुव्रीहिसंज्ञा च प्रयोजनम् अत्र वर्तते। उच्चधुरः नीचधुरः बहुव्रीहो प्रकृत्या पूर्वपदं भवति इत्येष स्वरः यथा स्यात् एतदर्थम् अत्र उच्यते। तो एवं एतस्य सूत्रस्यापि विषये अत्र विचारः अत्र सञ्जातः वर्तते। अग्रे तावत् सूत्रमस्ति न पूजनात्। न पूजनात् इति सूत्रविषये काशिकाकारः अत्र समादधाति यत् यान् शब्दान् उपादाय समासान्ताः विधीयन्ते राजाः सखेभ्यश्च इत्येवमादीन् यदा ते पूजनात् अर्थात पूजन वचनात् परे भवन्ति तदा समासान्तः न भवति। यथा सुराजा अतिराजा सुगौ अतिगौ अत्र भवति। पूजायां
स्वतिग्रहणं कर्तव्यं, स्वतिग्रहणं करणीयं भवति। अत्र ये मा भूत् परमराजः परमगवः इत्यत्र न भवति। प्राग् बहुव्रीहिग्रहणं च कर्तव्यं। बहुव्रीहि सख्यखणो इत्येवमादौ प्रतिषेधो न भवति। सुसक्तः अतिसक्तः स्वक्तः अत्यक्षः स्वक्षः अत्यक्षः एवं रूपेण। अत्र भाष्यकारः कथयति इदं प्रतिषिद्धम्। कः प्रतिषेधः? परिगणिताभ्यः प्रकृतिभ्यः समासान्तः विधीयते न च तत्र काचित् पूजनान्ता प्रकृति निर्दिश्यते। परिगणिताभ्यः प्रकृतिभ्यः समासान्तः प्रत्ययः विधीयते तत्र न काचित् पूजनान्तः प्रकृति निर्दिश्यन्ते नैतत् प्रतिषिद्धम्। नैवं विज्ञायते याभ्यः प्रकृतिभ्यः समासान्त विधीयते न चेत्ताः पूजनान्तः भवन्ति इति भवता कथनं वर्तते। कथं तर्हि न चेत्ताः पूजनात् पराः भवन्ति, अर्थात् पूजनात् पराः ताः भवन्त्येव नहि ताः प्रकृतयः इति तात्पर्यं वर्तते। पूजायां स्वतिं ग्रहणं अर्थात् पूजा विषये सु इत्यस्य अति इत्यस्य च ग्रहणं करणीयं। सुराजाः अतिराजाः एवं रूपेण। क्व मा भव कुत्र न भवति? परमगवः उत्तमगवः अत्र न भवति। प्राग् बहुव्रीहि ग्रहणं प्राग् बहुव्रीहि ग्रहणं च अर्थात् प्राग् बहुव्रीहि ग्रहणं च कर्तव्यम्। इह मा भूत् स्वक्षः अत्यक्षः अत्र न भवेत्। अतः बहुव्रीहि ग्रहणात् प्राक् इति करणीयं वर्तते। तो एवं एतस्य विषये चिन्तनमस्ति भाष्ये। अग्रे तावत् सूत्रं यत् वर्तते किमक्षेपे अर्थात् क्षेपे यः किं शब्दः ततः परस्य समासान्तः न भवति। यथा किं राजा यो न रक्षति, किं सखा यो भिद्रुह्यति, किं गौर यो न वहति, किं क्षेप किम इति क्षेपे इति समासः वर्तते। क्षेप इति किं? कस्य राजा किं राजा किं सखा किं गवः अत्र तु भवत्येव एवं प्रश्नः अत्र जायते। अतः क्षेप इति निन्दार्थे निन्दार्थे यदा किं शब्दस्य कुत्रचित् प्रयोगः तदा तस्मात् समस्तार्थ शब्दात् अत्र समासान्तर प्रत्ययः न भवति। यथा अत्र कस्य राजा किं राजा इति भवति, अत्र समासान्तः न भवति। अन्याः प्रक्रियाः वर्तन्ते। एवं शेष इति किमर्थं? कस्य राजा किं राजा क्षेप इति शक्यं कर्तुं कस्मात् न भवति कस्य राजा किं राजा इत्यत्र कथं न स्यात्? उच्यते लक्षण प्रत्यदुक्तो प्रत्यदुक्तस्य ग्रहणम् इति यत्र क्षेपः गम्यते तत्र भवेत् अन्यत्र न भवेत् इति कृत्वा तत्र समाधानम् एतस्य दत्तं वर्तते। तो एवं एतद्विषये सम्यक् विचारः सञ्जातः। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।